अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी महाराष्ट्र राज्यस्य अकोला नान्देड इति स्थलद्वये निर्वाचनजनसभाः सम्बोधयेत्। झारखण्ड राज्ये तावत् कांग्रेस दलस्य नेता राहुल गान्धिः उद्बोधयेत् जनसभाः। वक्फ संशोधन विधेयकम् उद्दिश्य संघटितस्य जेपीसी इत्येतस्य अद्य प्रभृति पञ्चराज्यानां यात्रा असमराज्यस्य गुवाहाटी स्थले हितधारकैः समं कुर्यात् संवादम्। हिमाचल प्रदेशे समोसा परिवेषण प्रकरणे वृथा राजनीतिकः प्रलापः। भारतीय जनता युवा मोर्चा इति एतत् अद्य कुर्यात् विरोध प्रदर्शनम्। संयुक्त राज्य अमेरिकीयेन ईरान वासिनम् आलक्ष्य ट्रम्प इत्येतस्य कथितहत्या प्रकरणे प्रयासारोपं प्रतिपादितवान्। FBI इति अन्वीक्षणदलेन षड्यन्त्रं विफलं कृतवान्। क्रीडावार्तायां प्रथमे 20-20 क्रिकेट स्पर्धाक्रमे भारतेन दक्षिणाफ्रीकादलं 61 धावनाङ्कैः पराभूतम्। चतुःस्पर्धायुतायां श्रृङ्खलायां प्राप्तम् अग्रत्वम्। इदानीं विस्तरेण वार्ताः। महाराष्ट्र विधानसभा निर्वाचनाय प्रचारः तीव्रं जायमानः अस्ति। अत्र क्रमे प्रधानमन्त्री नरेन्द्र मोदी तत्र अनुक्रमं द्वितीये दिने अर्थात् अद्य महाराष्ट्रस्य अकोला नान्देड इति स्थलद्वये जनसभाः सम्बोधयेत्। निजदल प्रत्याशी समर्थने च मतदानार्थं जनान् निवेदयेत्। अत्रान्तरे प्रधानमन्त्रिणा मोदिना सह महाराष्ट्रस्य मुख्यमन्त्री एकनाथः शिन्देः, उपमुख्यमन्त्री देवेन्द्र फडणवीसः, अजित पवारः अथ महाराष्ट्रस्य भाजपेति दलस्य अध्यक्षः बावनकुलेः अपि उपस्थिताः भवेयुः। अवधेयं यत् नान्देड जनपदस्य 9 विधानसभासनैः सममेव लोकसभायाः उपनिर्वाचनाय नवंबर मासस्य 20 दिनाङ्के मतदानं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी गतदिने महाराष्ट्र विधानसभा निर्वाचने प्रचाराभियानं समारब्धवान् आसीत्। एतदनु प्रधानमन्त्री धुले नासिक स्थलयोः जनसभाः सम्बोधितवान्। अत्रान्तरे प्रधानमन्त्री महाविकास अघाडीति संयुतिं समालोचितवान्। प्रधानमन्त्री उक्तवान् यत् महाविकास अघाडीति संयुतिः याने यानचालकस्थानमधिकृत्यैव कोलाहलं करोति। तत्रैव नासिक स्थले अपि निर्वाचन जनसभां सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी कथितवान् यत् देशे आधुनिकाधारभूत संरचनापरासु परियोजनासु महाराष्ट्रम् अग्रत्वं भजते। सममेव प्रधानमन्त्री महाराष्ट्रस्य जनता समक्षं निज प्रशासनस्य कार्यविवरणमपि ख्यापितवान्। महाराष्ट्र किस स्पीड से आगे बढ़ सकता है, पिछले 2.5 वर्ष में महायुति सरकार ने दिखाया है। आज देश में आधुनिक इंफ्रास्ट्रक्चर के प्रोजेक्ट्स में महाराष्ट्र बहुत आगे है। यहां हाईवेज और एक्सप्रेसवे बन रहे हैं। आधुनिक टेक्नोलॉजी से जुड़े क्षेत्रों में महाराष्ट्र में निवेश हो रहा है। प्रधानमन्त्री नरेन्द्र मोदी गतदिने महाराष्ट्रस्य धुले स्थले जैनाचार्यं रत्न सुन्दर सुरेश्वरीजी महाराजवर्यं मिलितवान्। एतत् सूचयन् प्रधानमन्त्री स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् जैनाचार्यं रत्न सुन्दर सुरेश्वरीजी महाराज साहेब इत्यमुं मिलितवान्। समाजसेवाध्यात्मक्षेत्रे तदीयं योगदानं प्रशंसनीयम् अस्ति। असौ निज विपुल लेखनम् अवलम्ब्य अपि प्रथितः अस्ति। झारखण्ड राज्ये प्रथमचरणात्मक निर्वाचनाय प्रचारः सजवं जायमानः अस्ति। अत्र क्रमे भारतीय जनता पार्टीति दलं झारखण्ड राज्ये प्रचारार्थं सर्वात्मना प्रयतते।
तावत् अद्य भाजपेति दलस्य अध्यक्षः अथ केन्द्रीयमन्त्री जेपी नड्डा विश्रामपुरे अथ रामगढ़स्थले च जनसभाः सम्बोधयेत्। तत्रैव भाजपादलस्य वरिष्ठः नेता अथ गृहमन्त्री अमितशाहः छतरपुर, हजारीबाग, पोटका, जमशेदपुरेषु जनसभाः सम्बोधयेत्। रक्षामन्त्री राजनाथसिंहः अपि तत्र राज्ये खूंटी, चतरास्थलयोः कुर्यात् निर्वाचनप्रचारम्। तत्रैव कांग्रेस दलस्य नेता राहुल गांधी अपि झारखण्डराज्यस्य बाघमारा, मानगो स्थलयोः निर्वाचनजनसभाः सम्बोधयेत्। असौ मानगो इत्यत्र आगत्य हनुमन्मन्दिरे पूजनमपि कुर्यात् इत्यस्ति तदीयः निर्वाचनप्रचारपूर्वः कार्यक्रमः। झारखंड राज्ये भाजपा इति दलस्य सहयोगी दलम् आजसू इत्येतत् गतदिने आगामि विधानसभा निर्वाचनमुद्दिश्य स्वीयं संकल्पपत्रं प्रकाशितवान्। अत्रावसरे आजसू इति दलस्य प्रमुखः सुदेश महतो इत्येषः कथितवान् यत् साम्प्रतिकं प्रशासनं वृत्त्यवसरप्रदानपरं प्रशासनं भविष्यति। सः एतदपि उक्तवान् यत् वृत्त्यवसरप्रदानार्थं राज्यस्य प्रतिविधानसभा क्षेत्रम् उद्योगस्थापना अपि करिष्यते। एतदतिरिच्य संकल्पपत्रे बीपीएल इति विशेषतया वंचितपरिवारेभ्यः निर्धारितं शुल्कमुक्तं विद्युत् सौविध्यमपि प्रदास्यते। केन्द्रीयः गृहमन्त्री अथ भाजपा इति दलस्य वरिष्ठः नेता अमितशाहः अपि महाराष्ट्रराज्ये निर्वाचनजनसभाः सम्बोधितवान्। अत्रान्तरे असौ शिराला महाअघाड़ीति दलम् आलक्ष्य तुष्टिप्रकरणारोपं प्रकाशितवान्। सः उक्तवान् यत् निर्वाचने महाअघाड़ीति दलं विजयते चेत् तत् कृषकाणां भूमिं वक्फ बोर्ड इति मंडलाय प्रदास्यति। मैं पवार साहब को पूछने आया, उद्धव जी को पूछना चाहता हूं, मुझे बताइए वक्फ बोर्ड का आप समर्थन करोगे या विरोध करोगे? वो जवाब नहीं देंगे। मैं आपको बता देता हूं, वो वक्फ बोर्ड का विरोध करेंगे सिराला वालों। और अघाड़ी की सरकार गलती से भी आ गई तो किसानों की भूमि वक्फ बोर्ड के नाम पर करने का भी काम करेगी, वक्फ बोर्ड के नाम पर। मगर आप चिंता मत करो, केंद्र में आप लोगों ने नरेंद्र मोदी सरकार बनाई है, नरेंद्र मोदी सरकार। वक्फ संशोधन विधेयकम् उद्दिश्य संघटितायाः संयुक्त संसदीय समितेः अद्य प्रभृति पञ्चराज्यानां यात्रा आरब्धा स्यात्। असमराज्यस्य गुवाहाटी स्थले हितधारकैः समं संयुक्त संसदीय समितिः सम्बद्धं संवादमपि कुर्यात्। ततः मेघालय, मणिपुर, त्रिपुरादिराज्यानाम् अपि अल्पसंख्यकायोगानां प्रतिनिधिभिः समम् अपि सम्बद्धं संवादं कुर्यात्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भ्रष्टाचार निवारणार्थं केन्द्रप्रशासनस्य प्रयत्नानां प्रशंसाम् अकरोत्। असौ अवदत् यत् भ्रष्टाचारस्य निवारणाय प्रशासनेन बहवः प्रयासाः कृताः सन्ति, येषु प्रत्येकस्मिन् क्षेत्रे पारदर्शितायाः कृते आन्तर्जालिक विपणेन आरम्भः अपि अन्तर्भवति। भ्रष्टाचार निवारण विधौ अपि प्रशासनपक्षतः संशोधनं कृतमस्ति। एतेन सहैव प्रशासनेन धनशोधनप्रकरणे अपि कठोरकार्याणि विधाय कोटिरूप्यकाणि अपि निगृहीतानि सन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भ्रष्टाचार विषये शून्य सहिष्णुतायाः नीतिं समालक्ष्य अपि प्रशासनम् अभिनन्दितवती अपि। देशे भ्रष्टाचारस्य निवारणमपि स्वच्छताभियानस्य एव भागः इति असौ सबलं प्रतिपादितवती। शीर्षन्यायालयस्य 7 न्यायाधीशानां पीठेन गतदिने अल्पसंख्यकसंस्थानस्य स्तरं परिभाषितम्। एतदनु अलीगढ़ मुस्लिम विश्वविद्यालय प्रकरणे शीर्षन्यायालयस्य न्यायाधीशत्रयं निर्धारितं नियमानुगुणं निर्णयं करिष्यति यत् अलीगढ़ मुस्लिम विश्वविद्यालयस्य अल्पसंख्यक इत्याख्यं स्तरं यथावस्थं प्रवर्तयिष्यति उत न। तावदेतस्मिन् प्रकरणे अलीगढ़ मुस्लिम यूनिवर्सिटी इति विश्वविद्यालये कुलपतिपदासीना नईमा खातून इत्येषा शीर्षन्यायालयस्य निर्णयम् अवलम्ब्य स्वीयं विचारं प्रकटितवती। अथ उक्तवती यद् वयं शीर्षन्यायालयेन प्रदत्तस्य निर्णयस्य सम्मानं कुर्मः। सहैव अग्रिमं कार्याचरणम् आलक्ष्य विधिविशेषज्ञैः समं चर्चां करिष्यामः।
भाजपा इत्येतस्य दलस्य राष्ट्रियः प्रवक्ता प्रदीप भण्डारी इत्यसौ कांग्रेस दलं लक्षितवान्। उक्तवान् च यत् प्रियङ्का वाड्रा इत्यसौ राहुल गान्धी च जमाती इस्लामी इत्येतस्याः संस्थायाः समर्थनम् अभियाच्य स्वस्थानं स्पष्टं कृतवन्तौ यत् कांग्रेस दलं स्वकीयं दलम् आधुनिके मुस्लिम लीग इत्येतेन रूपेण चालयितुम् इच्छति। वस्तुतः कांग्रेस दलं खण्डभाजकानां संघटनानां संयुतिमात्रमस्ति, किं वा कांग्रेस दलं तु सम्पूर्णतः साम्प्रदायिकं तुष्टीकरणप्रवर्धकं च दलम् अस्ति। संयुक्तराज्यामेरिकादेशः ईरान वासिनम् आलक्ष्य ट्रम्प इत्येतस्य हत्या प्रयासरूपम् आरोपं प्रतिपादितवान्। FBI इति अन्वीक्षणदलेन एतस्य षड्यन्त्रस्य वैफल्यं सुनिश्चितम्। वस्तुतः संघीय न्यायालये तत्र परिदेवनानुसारेण आरोपः एषः समक्षम् आगतः। ध्यातव्यमस्ति यत् संघीयाधिकारिणः पूर्वतः एव वदन्तः सन्ति यत् ईरान देशपक्षतः संयुक्तराज्यामेरिकीयभूम्यां ट्रम्प इत्येतं समेत्य अनेकेषाम् अधिकारिणां हत्या प्रयासाः भवितुम् अर्हाः इति। क्रिकेट क्रीडायाः 20-20 स्पर्धापरा श्रृङ्खला भारत दक्षिण अफ्रीका दलयोः मिथः ह्यः प्रभृति समारब्धा। चतुः स्पर्धात्मिकायाः श्रृङ्खलायाः प्रथमस्पर्धा ह्यः डर्बन् इत्यत्र क्रीडितं गता, यत्र भारतीयेन दलेन 61 धावनाङ्कैः दक्षिण अफ्रीका दलं पराजितम्। सञ्जू सैम्सन् इत्यसौ तावत् 70 धावनाङ्कानां विशेषप्रदर्शनबलात् भारतं प्रबलस्थित्याम् अकरोत्। नाम भारतीयदलेन प्रथमपर्याये क्रीडता 2200 धावनाङ्काः समर्जिताः। अथ लक्ष्यावाप्तये सिद्धेन दक्षिण अफ्रीकादलेन केवलं 41 धावनाङ्कान् एव स्रष्टुं सामर्थ्यम् अधिगतम्। तावत् ध्यातव्यमेतत् यत् एतस्यां श्रृङ्खलायां सूर्यकुमार यादवस्य नेतृत्वे भारतीयं दलं क्रीडति, अथ मुख्यप्रशिक्षणरूपेण तत्र VVS लक्ष्मण इत्यसौ कार्यभारं निभालयति इति। प्रियदर्शकाः, अद्य वार्तावल्याः अभिनवाङ्कं भवन्तः सायं 6:30 वादने द्रष्टुं शक्नुवन्ति। तावत् पश्यन्तु एतत् प्रचारपरं लघुचलचित्रम्। मुत्सुकेवाङ्कमुपैति सिद्धिः। सद्य एव समायोजितं गतं बौद्धशिखरसम्मेलनम्। प्राच्यविद्या, भारतविद्या, संस्कृतविद्या इति पदत्रयम् अन्योन्याश्रयेण सम्बध्यते। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।